अथ 26 सर्गः। अभिवाद्य तु कौसल्याम् रामः सम्प्रस्थितो वनम् कृतस्वस्त्ययनो मात्रा धर्मिष्ठे वर्त्मनि स्थितः विराजयन् राजसुतो राजमार्गम् नरैर्वृतम् हृदयान्याममन्थेव जनस्य गुणवत्तया वैदेही चापि तत्सर्वम् न शुश्राव तपस्विनी तदेव हृदि तस्याश्च यौवराज्याभिषेचनम् देवकार्यम् स्म सा कृत्वा कृतज्ञा हृष्टचेतना अभिज्ञा राजधर्माणाम् राजपुत्री प्रतीक्षति प्रविवेशाथ रामस्तु स्ववेश्मसु विभूषितम् प्रहृष्टजनसम्पूर्णम् ह्रिया किञ्चिदवाङ्मुखः अथ सीता समुत्पत्य वेपमाना च तम् पतिम् अपश्यच्छोकसन्तप्तम् चिन्ता व्याकुलितेन्द्रियम् ताम् दृष्ट्वा स हि धर्मात्मा न शशाकमनोगतम् तम् शोकम् राघवः सोढुम् ततो विवृतताम् गतः विवर्णवदनम् दृष्ट्वा तम् प्रस्विन्नममर्षणम् आह दुःखाभिसन्तप्ता किमिदानीमिदम् प्रभो अद्य बार्हस्पतः श्रीमान् युक्तः पुष्येण राघव प्रोच्यते ब्राह्मणैः प्राज्ञैः केन त्वमसि दुर्मनाः न ते शतशलाकेन जलफेन निभेन च आवृतम् वदनम् वल्गुच्छत्रेणाभिविराजते यजनाभ्याम् च मुख्याभ्याम् शतपत्रनिभेक्षणम् चन्द्रहंसप्रकाशाभ्याम् वीज्यते न तवाननम् वाग्मिनो वन्दिनश्चापि प्रहृष्टास्त्वान्नरर्षभा स्तुवन्तो नाद्य दृश्यन्ते मङ्गलैः सूतमागधाः न ते क्षौद्रम् च दधि च ब्राह्मणा वेदपारगाः मूर्ध्नि मूर्धाभिषिक्तस्य ददति स्म विधानतः न त्वाम् प्रकृतयः सर्वाः श्रेणीमुख्याश्च भूषिताः अनुव्रजितुमिच्छन्ति पौरजानपदास्तथा चतुर्भिर्वेगसम्पन्नैर्हयैः काञ्चनभूषणैः मुख्यः पुष्परथो युक्तः किम् न गच्छति ते ग्रतः न हस्ती चाग्रतः श्रीमान् सर्वलक्षणपूजितः प्रयाणे लक्ष्यते वीरकृष्णमेघगिरिप्रभः न च काञ्चन चित्रम् ते पश्यामि प्रियदर्शन भद्रासनम् पुरस्कृत्य यान्तम् वीरपुरःसरम् अभिषेको यदा सज्जः किमिदानीमिदम् तव अपूर्वो मुखवर्णश्च न प्रहर्षश्च लक्ष्यते इतीव विलपन्तीम् ताम् प्रोवाच रघुनन्दनः सीते तत्र भवांस्तातः प्रव्राजयति माम् वनम् कुले महति सम्भूते धर्मज्ञे धर्मचारिणी शृणु जानकि येनेदम् क्रमेणाद्यागतम् मम राज्ञा सत्यप्रतिज्ञेन पित्रा दशरथेन वै कैकेय्यै मम मात्रे तु पुरा दत्तौ महावरौ तयाद्य मम सज्जेऽस्मिन्नभिषेके नृपोद्यते प्रचोदितः स समयो धर्मेण प्रतिनिर्जितः 14 हि वर्षाणि वस्तव्यम् दण्डके मया पित्रा मे भरतश्चापि यौवराज्ये नियोजितः सोऽहम् त्वामागतो द्रष्टुम् प्रस्थितो विजनम् वनम् भरतस्य समीपे तेनाहम् कथ्यः कदाचन वृद्धियुक्ता हि पुरुषा न सहन्ते परस्तवम् तस्मान्न ते गुणाः कथ्या भरतस्याग्रतो मम अहम् तेनानुवक्तव्यो विशेषेण कदाचन अनुकूलतया शक्यम् समीपे तस्य वर्तितुम् तस्मै दत्तम् नृपतिना यौवराज्यम् सनातनम् सप्रसाद्यस्त्वया सीते नृपतिश्च विशेषतः अहम् चापि प्रतिज्ञाम् ताम् गुरोः समनुपालयन् वनमद्यैव यास्यामि स्थिरी भव मनस्विनी याते च मयि कल्याणि वनम् मुनिनिषेवितम् व्रतोपवासपरया भवितव्यम् त्वया नघे कल्यमुत्थाय देवानाम् कृत्वा पूजाम् यथाविधि वन्दितव्यो दशरथः पिता मम जनेश्वरः माता च मम कौसल्या वृद्धा सन्तापकर्षिता धर्ममेवाग्रतः कृत्वा त्वत्तः सम्मानमर्हति वन्दितव्याश्च ते नित्यम् याः शेषा मम मातरः
स्नेहप्रणयसम्भोगैः समाहि मम मातरः भ्रातृपुत्रसमौ चापि द्रष्टव्यौ च विशेषतः त्वया भरतशत्रुघ्नौ प्राणैः प्रियतरौ मम विप्रियम् च न कर्तव्यम् भरतस्य कदाचन स हि राजा च वैदेहि देशस्य च कुलस्य च आराधिता हि शीलेन प्रयत्नैश्चोपसेविताः राजानः सम्प्रसीदन्ति प्रकुप्यन्ति विपर्यये औरस्यानपि पुत्रान् हि त्यजन्त्यहितकारिणः समर्थान् सम्प्रगृह्णन्ति जनानपि नराधिपाः सा त्वम् वसेह कल्याणि राज्ञः समनुवर्तिनी भरतस्य रता धर्मे सत्यव्रतपरायणा अहम् गमिष्यामि महावनम् प्रिये त्वया हि वस्तव्यमिहैव भामिनी यथा व्यलीकम् कुरुषेण कस्यचित् तथा त्वया कार्यमिदम् वचो मम इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे 26 सर्गः।